शरीरं स्वरूपं यथा वा कलत्रं यशश्चारुचित्रं धनं मेरुतुल्यं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 कलत्रं धनं पुत्रपौत्रादि सर्वं गृहं बान्धव सर्वमेतदिजातं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 षडाङ्गादिवेदो मुखे शास्त्रविद्या कवित्वादिगद्यं सुपद्यं करोति मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 विदेशेषु मान्यः स्वदेशेषु धन्यः सदाचारवृत्तेषु मत्तो न चान्यः मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 क्षमामण्डले भूपभूपालवृन्दै सदा सेवितं यस्य पादारविन्दं मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 यशो मे गतं दिक्षुदाना प्रतापा जगद्वस्तु सर्वं करे यत्प्रसादात् मनश्चेन लग्नं गुरोरङ्घ्रिपद्मे तदकिं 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 न भोगेन योगेन वा वाजिराजौ न कान्तिर्न